श्रीगृहशान्तिस्तोत्रम्। नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषका नराः। साधकानां शिवाः सन्तु स्वाम्नाय परिपालनम्। नन्दन्तु मातरः सर्वा जयन्तु योगिनी गणाः। जयन्तु सिद्धा डाकिन्यो जयन्तु गुरुशक्तयः। नन्दन्तु ह्यनिमाद्याश्च नन्दन्तु गुह्यकादयः। नन्दन्तु भैरवाः सर्वे सिद्धिविद्याधरादयः। ये चाम्नाय विशुद्धाश्च मन्त्रिणः शुद्धबुद्धयः। सर्वदा नन्दयानन्दम् नन्दन्तु कुलपालकाः। इन्द्राद्यास्तर्पिताः सन्तु तृप्यन्तु वास्तुदेवताः। चन्द्रसूर्यादयो देवास् तृप्यन्तु गुरुभक्तितः। नक्षत्राणि ग्रहा योगाः कर्णाद्यास्तथा परे। ते सर्वे सुखिनो यान्तु मासाश्च तिथयस्तथा। तृप्यन्तु पितरः सर्वे ऋतवो संवत्सरादयः। खेचरा भूचराश्चैव तृप्यन्तु मम भक्तितः। अन्तरिक्षचरा घोरा ये चान्ये देवयोनयः। सर्वे तु सुखिनो यान्तु सर्वा नद्यश्च पक्षिणः। पर्वताः सुखिनः सन्तु तथा तत्कन्दरा गुहाः। ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा। तीर्थानि पशवो गावो याश्चान्याः पुण्यभूमयः। वृद्धाः पतिव्रता नार्यः शिवं कुर्वन्तु मे सदा। शिवं सर्वत्र मे चास्तु पुत्रदारधनादिषु। राजानः सुखिनः सन्तु क्षेममार्गे तु मे सदा। शुभा मे दिवसा यान्तु शिवास्तिष्ठन्तु मे शिवाः। द्वेष्टारः साधका नाम च सदैव मान्याय दूषकाः। डाकिनी नाम मुखे यान्तु तृप्ताश्च ते शुताः। शत्रवो नाशमा यान्तु मम निन्दाकराः सदा। ये निन्दका ते विपदं प्रयान्तु ये साधकास्ते प्रभवन्तु सिद्धाः। ये सर्ववीराः करुणावलोकात् पुनः पुरात्मनमं सन्निधस्त्वा। नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषका नराः। साधकानां शिवाः सन्तु स्वाम्नाय परिपालनम्। नन्दन्तु मातरः सर्वा जयन्तु योगिनी गणाः। जयन्तु सिद्धा डाकिन्यो जयन्तु गुरुशक्तयः। नन्दन्तु ह्यनिमाद्याश्च नन्दन्तु गुह्यकादयः। नन्दन्तु भैरवाः सर्वे सिद्धिविद्याधरादयः। ये चाम्नाय विशुद्धाश्च मन्त्रिणः शुद्धबुद्धयः। सर्वदा नन्दयानन्दम् नन्दन्तु कुलपालकाः। इन्द्राद्यास्तर्पिताः सन्तु तृप्यन्तु वास्तुदेवताः। चन्द्रसूर्यादयो देवास् तृप्यन्तु गुरुभक्तितः। नक्षत्राणि ग्रहा योगाः कर्णाद्यास्तथा परे। ते सर्वे सुखिनो यान्तु मासाश्च तिथयस्तथा। तृप्यन्तु पितरः सर्वे ऋतवो संवत्सरादयः।
खेचरा भूचराश्चैव तृप्यन्तु मम भक्तितः अंतरिक्षचरा घोरा ये चान्ये देवयोनयः सर्वे तु सुखिनो यान्तु सर्वा नद्यश्च पक्षिणः पर्वताः सुखिनः सन्तु तथा तत्कन्दरा गुहाः ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा तीर्थानि पशवो गावो याश्चान्याः पुण्यभूमयः वृद्धाः पतिव्रता नार्यः शिवं कुर्वन्तु मे सदा शिवं सर्वत्र मे चास्तु पुत्रदारधनादिषु राजानः सुखिनः सन्तु क्षेममार्गे तु मे सदा शुभा मे दिवसा यान्तु शिवास्तिष्ठन्तु मे शिवाः द्वेष्टारः साधकानाम च सदैव मान्याय दूषकाः डाकिनीनां मुखे यान्तु तृप्ताश्च तेषु ताः शत्रवो नाशमा यान्तु मम निन्दाकराः सदा ये निन्दका ते विपदं प्रयान्तु ये साधकास्ते प्रभवन्तु सिद्धाः ये सर्ववीराः करुणावलोकात् पुनः पुरात्मनमं सन्निधस्त्वा नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषका नराः साधकानां शिवाः सन्तु स्वाम्नाय परिपालनम् नन्दन्तु मातरः सर्वा जयन्तु योगिनी गणाः जयन्तु सिद्धा डाकिन्यो जयन्तु गुरुशक्तयः नन्दन्तु ह्यनिमाद्याश्च नन्दन्तु गुह्यकादयः नन्दन्तु भैरवाः सर्वे सिद्धिविद्याधरादयः ये चाम्नाय विशुद्धाश्च मन्त्रिणः शुद्धबुद्धयः सर्वदा नन्दयानन्दं नन्दन्तु कुलपालकाः इन्द्राद्यास्तर्पिताः सन्तु तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास् तृप्यन्तु गुरुभक्तितः नक्षत्राणि ग्रहा योगाः कर्णाद्यास्तथा परे ते सर्वे सुखिनो यान्तु मासाश्च तिथयस्तथा तृप्यन्तु पितरः सर्वे ऋतवो संवत्सरादयः खेचरा भूचराश्चैव तृप्यन्तु मम भक्तितः अंतरिक्षचरा घोरा ये चान्ये देवयोनयः सर्वे तु सुखिनो यान्तु सर्वा नद्यश्च पक्षिणः पर्वताः सुखिनः सन्तु तथा तत्कन्दरा गुहाः ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा तीर्थानि पशवो गावो याश्चान्याः पुण्यभूमयः वृद्धाः पतिव्रता नार्यः शिवं कुर्वन्तु मे सदा शिवं सर्वत्र मे चास्तु पुत्रदारधनादिषु राजानः सुखिनः सन्तु क्षेममार्गे तु मे सदा शुभा मे दिवसा यान्तु शिवास्तिष्ठन्तु मे शिवाः द्वेष्टारः साधकानाम च सदैव मान्याय दूषकाः डाकिनीनां मुखे यान्तु तृप्ताश्च तेषु ताः शत्रवो नाशमा यान्तु मम निन्दाकराः सदा
ये निन्दका ते विपदं प्रयान्तु, ये साधकास्ते प्रभवन्तु सिद्धाः। ये सर्ववीराः करुणावलोकात् पुनः पुरात्मनमं सन्निधस्त्वा। नश्यन्तु प्रेतकूष्माण्डा, नश्यन्तु दूषका नराः। साधकानां शिवाः सन्तु स्वाम्नाय परिपालनम्। नन्दन्तु मातरः सर्वा, जयन्तु योगिनी गणाः। जयन्तु सिद्धा डाकिन्यो, जयन्तु गुरुशक्तयः। नन्दन्तु ह्यनिमाद्याश्च, नन्दन्तु गुह्यकादयः। नन्दन्तु भैरवाः सर्वे, सिद्धिविद्याधरादयः। ये चाम्नाय विशुद्धाश्च, मन्त्रिणः शुद्धबुद्धयः। सर्वदा नन्दयानन्दं, नन्दन्तु कुलपालकाः। इन्द्राद्यास्तर्पिताः सन्तु, तृप्यन्तु वास्तुदेवताः। चन्द्रसूर्यादयो देवास्तृप्यन्तु गुरुभक्तितः। नक्षत्राणि ग्रहा योगाः, कर्णाद्यास्तथा परे। ते सर्वे सुखिनो यान्तु, मासाश्च तिथयस्तथा। तृप्यन्तु पितरः सर्वे, ऋतवो संवत्सरादयः। खेचरा भूचराश्चैव, तृप्यन्तु मम भक्तितः। अन्तरिक्षचरा घोरा ये, चान्ये देवयोनयः। सर्वे तु सुखिनो यान्तु, सर्वा नद्यश्च पक्षिणः। पर्वताः सुखिनः सन्तु, तथा तत्कन्दरा गुहाः। ऋषयो ब्राह्मणाः सर्वे, शान्तिं कुर्वन्तु मे सदा। तीर्थानि पशवो गावो, याश्चान्याः पुण्यभूमयः। वृद्धाः पतिव्रता नार्यः, शिवं कुर्वन्तु मे सदा। शिवं सर्वत्र मे चास्तु, पुत्रदारधनादिषु। राजानः सुखिनः सन्तु, क्षेममार्गे तु मे सदा। शुभा मे दिवसा यान्तु, शिवास्तिष्ठन्तु मे शिवाः। द्वेष्टारः साधकानाम, च सदैव मान्याय दूषकाः। डाकिनीनां मुखे यान्तु, तृप्ता तृप्ताश्च तेषु ताः। शत्रवो नाशमायान्तु, मम निन्दाकराः सदा। ये निन्दका ते विपदं प्रयान्तु, ये साधकास्ते प्रभवन्तु सिद्धाः। ये सर्ववीराः करुणावलोकात् पुनः पुरात्मनमं सन्निधस्त्वा। नश्यन्तु प्रेतकूष्माण्डा, नश्यन्तु दूषका नराः। साधकानां शिवाः सन्तु स्वाम्नाय परिपालनम्। नन्दन्तु मातरः सर्वा, जयन्तु योगिनी गणाः। जयन्तु सिद्धा डाकिन्यो, जयन्तु गुरुशक्तयः। नन्दन्तु ह्यनिमाद्याश्च, नन्दन्तु गुह्यकादयः। नन्दन्तु भैरवाः सर्वे, सिद्धिविद्याधरादयः। ये चाम्नाय विशुद्धाश्च, मन्त्रिणः शुद्धबुद्धयः। सर्वदा नन्दयानन्दं, नन्दन्तु कुलपालकाः। इन्द्राद्यास्तर्पिताः सन्तु, तृप्यन्तु वास्तुदेवताः।
चंद्रसूर्यादयो देवास् तृप्यन्तु गुरुभक्तितः। नक्षत्राणि ग्रहा योगाः कर्णाद्यास्तथा परे। ते सर्वे सुखिनो यान्तु मासाश्च तिथयस्तथा। तृप्यन्तु पितरः सर्वे ऋतवो संवत्सरादयः। खेचरा भूचराश्चैव तृप्यन्तु मम भक्तितः। अंतरिक्षचरा घोरा ये चान्ये देवयोनयः। सर्वे तु सुखिनो यान्तु सर्वा नद्यश्च पक्षिणः। पर्वताः सुखिनः सन्तु तथा तत्कन्दरा गुहाः। ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा। तीर्थानि पशवो गावो याश्चान्याः पुण्यभूमयः। वृद्धाः पतिव्रता नार्यः शिवं कुर्वन्तु मे सदा। शिवं सर्वत्र मे चास्तु पुत्रदारधनादिषु। राजानः सुखिनः सन्तु क्षेममार्गे तु मे सदा। शुभा मे दिवसा यान्तु शिवास्तिष्ठन्तु मे शिवाः। द्वेष्टारः साधकानाम च सदैव मान्याय दूषकाः। डाकिनीनां मुखे यान्तु तृप्ताश्च तेषु ताः। शत्रवो नाशमा यान्तु मम निन्दाकराः सदा। ये निन्दका ते विपदं प्रयान्तु ये साधकास्ते प्रभवन्तु सिद्धाः। ये सर्ववीराः करुणावलोकात् पुनः पुरात्मनमं सन्निधस्त्वा।